संस्कृतं नास्ति तत्रापि आनयामः, यत्र अस्ति तत्रितोपि वैभवं पूर्णं वातावरणं भवेत्। अतः वयं सर्वे इदानीं मिलित्वा मात्र देहल्यां संस्कृत वातावरण आनयनस्य दायित्वं संस्कृतभारत्या एव नास्ति, संस्कृत विभागस्य अपि अस्ति, संस्कृत विश्वविद्यालयस्य अपि अस्ति, शिक्षा विभागस्य अपि अस्ति, केन्द्रीय संस्कृत विश्वविद्यालयस्य अपि अस्ति। सर्वेषाम् अस्माकं दायित्वम् अस्ति, पुरोहितस्य दायित्वम् अस्ति अपि अस्ति, कथावाचकस्य दायित्वम् अपि अस्ति। या संस्कृत रोटिकां खादति, यस्य गृहे संस्कृतकारणेन वैभवम् आगतं, यस्य जीवने संस्कृतकारणेन सर्वविधं वैभवं वैशिष्ट्यम् आगतं, तेन संस्कृतस्य वैभवम् आनयनाय चिन्तनीयं भवेत्। मिलित्वा चिन्तनं कुर्मः। एषः तु प्रथमः कार्यक्रमः। अग्रे इतोपि किं किं भविष्यति तस्य इतोपि कल्पनां कुर्वन्तु, मिलित्वा साधयामः। इदानीं तु एतत् तु इदानीम् आरम्भिकं चिन्तनमस्ति। भवन्तः यदि इच्छन्ति देहल्यां संस्कृतं भवेत्, अहम् एकं वाक्यं बहुधा वदामि स्म, दिल्ली बदलेगी तो देश बदलेगा। देहल्यां परिवर्तनम् आनयामः, संस्कृतस्य ज्वाला प्रतिजन हृदि ज्वालयामः। आगामिनी काले अस्माकम् अनुकूलं वायुमण्डलं भविष्यति। अग्रिमस्य युगस्य मन्त्रः अस्ति सं यो गी आ वे। एतेन मन्त्रेण भारतदेशः पुनः विश्वगुरु भविष्यति। समनां संगणकं, संगणकस्य कृते सर्वश्रेष्ठा भाषा का संस्कृतं। योगस्य भाषा का न श्रूयते, उत्साह नास्ति। संस्कृतं। श्रीमद् भगवद गीताया भाषा का, आयुर्वेदस्य भाषा का, वेदस्य भाषा का, सर्वेषां मूले संस्कृतं खलु। संगणकं यदि तादृशं साधनीयं चेत् संस्कृतज्ञं विना तत् साधयितुं न शक्नुवन्ति। अतः यावत् पर्यन्तं संस्कृतज्ञः तस्मिन् विषये चिन्तनं न करिष्यति, मात्र चत्वारः विषयाः तत्र अपेक्षिता, पद वाक्य प्रमाण तर्क। एते चत्वारः विषयाः यस्मिन् दिवसे तस्मिन् संगणके स्थापिता भविष्यन्ति। पदमनाम सुप्तिगन्तं पदम, सुप और तिङ् व्यवस्था। वाक्यं, वाक्य विषये कारक विशेष विशेषण विभक्ति व्यवस्था। प्रमाणम अष्टाध्यायी जगन्माता अमरकोश जगत्पिता, किम शुद्धम किम उत्तम, शुद्धम किम अशुद्धम, कस्य कति पर्यायवाचिनः सन्ति। अतः इदानीं सूर्य लेखनीय अस्ति वा मित्रं लेखनीयम् अस्ति वा, सूर्यमुक्तं वा मित्रमुक्तं, तस्य प्रमाणकर्ता के अष्टाध्यायी जगन्माता अमरकोश जगत्पिता। शुद्धं वा अशुद्धं वा, पुल्लिंगं वा स्त्रीलिंगं वा। चतुर्थं किम, तर्क बुद्धि तस्मिन् संगणके आनेतव्या। तर्क बुद्धि कदा आगमिष्यति, यदा तर्कशास्त्राणि तत्र रोपितानि भविष्यन्ति। एतत् सर्वं कार्यं वयं संस्कृतज्ञाः एव कर्तुं शक्नुमः। वयं संस्कृतं कीदृशं दर्शयितुम् इच्छामः छात्राणां पुरतः, दर्शयामः खलु। कठिनं नास्ति, सरलम् अस्ति। मया स्वस्य वैशिष्ट्यं न दर्शनीयं। कक्षासु आचार्याः स्वस्य वैशिष्ट्यं दर्शयन्ति। अहम् एकवारम् एकं पृष्टवान्, तस्य एकं प्रसङ्गम् एकस्य विश्वविद्यालयस्य एम् ए अन्तिमे वदामि। एकः प्रतिदिनं छात्रः बहु विलम्बेन आगच्छति स्म। वैशिष्ट्य प्रदर्शनस्य दुष्परिणामं वदामि। स आगच्छति, प्राध्यापकः, विश्वविद्यालयस्य घटना, प्राध्यापकः तर्जयति, मानद्य विलम्बेन आगतवान्। पुनः स द्वितीय दिवसे तथैव विलम्बेन गतवान्। तृतीय दिवसे प्राध्यापकस्य तु महाकोपः, भो बलिवर्धः, भवान् अद्यापि पुनः विलम्बेन आगतवान्। सः छात्रः तु बलिवर्धः किं भवति सः न जानाति। गुरुजी मैं कहाँ बलिवर्ध, बलिवर्ध तो आप ही है। बलिवर्ध नाम बैल। एषा सत्य घटना, कस्य स्थानस्य तद् न वदामि। अतः वैशिष्ट्यम् अस्माभिः स्वस्य न दर्शनीयम्। स्वस्य वैशिष्ट्यं दर्शयामः चेत् दुष्परिणामाः ते भवन्ति। संस्कृतस्य वैशिष्ट्यं दर्शयामः। संस्कृतस्य वैशिष्ट्यं दर्शयितुं वयं सुगमतया सरलतया संस्कृतं पाठयामः। संस्कृतं संस्कृतमाध्यमेन पाठयामः। इदानीं भवतां पुरतः एकमेव अस्मिन् प्रशिक्षणवर्गे किं भवति, अस्मिन् प्रशिक्षणवर्गे भवतां संस्कृतं संस्कृतमाध्यमेन कथं पाठनीयं श्रद्धया पठन्तु। 10 दिनाभ्यन्तरे भवन्तः यं कमपि जनं संस्कृतं संस्कृतमाध्यमेन पाठयितुं शक्नुवन्ति। एका पाठनपद्धतिः अस्ति, तस्याः पाठनपद्धतेः शिक्षणं भविष्यति। अतः
अहम जानामि एषा अहंकारः कतिचन दिनानि पार्श्वे स्थापनीय यद् भवन्तः जानन्ति तद् भवदीयमेव यद् वयं पाठयामः तद् अन्यत्र पाठितं न भविष्यति अहं तु विश्वविद्यालये यदा विद्यालयं प्रथमं दिवसे यदा आगतः तदा अहम् एकं वाक्यम् उक्तवान् भाषा शिक्षणस्य 4 कौशलानि भवन्ति तेषु कौशलद्वये भवतां वैशिष्ट्यं कौशलद्वये संस्कृतभारत्या वैशिष्ट्यं पठनं लेखनं कथं करणीयं तस्मिन् विषये भवन्तः एव प्रमाणभूताः विश्वविद्यालयस्य आचार्याः श्रवणं संभाषणं कथं करणीयं तस्य कृते प्रमाणभूताः संस्कृतभारत्या प्रत्येकमपि कार्यकर्ता यः 10-20 घण्टा मध्ये यं कमपि जनं संस्कृतं पाठयितुं शक्नोति अतः इदानीं संस्कृतभारती देहली विश्वविद्यालय संस्कृतभारती केन्द्रीय विश्वविद्यालयस्य संयोगः प्रचलति कौशलद्वयं भवतां कौशलद्वयम् अस्माकं भवतां तु 4 अपि कौशलानि श्रवणं संभाषणं पठनं लेखनं भवन्तः चतुर्कलाः पूर्णाः भविष्यन्ति संस्कृतभारती केन्द्रीय विश्वविद्यालय संयोगेन संस्कृतभारती देहली विश्वविद्यालयस्य संयोगेन वयं भवत्सु निपुणता श्रवणस्य अपि भविष्यति संभाषणस्य अपि भविष्यति पठनस्य अपि भविष्यति लेखनस्य अपि भविष्यति भवन्तः इच्छन्ति वा आम् न उत्साहेन इच्छन्ति अतः अत्र यद् पाठनं भवति तद् भवतां हिताय अस्ति अत्र यद् पाठनं भवति देहल्यां संस्कृत वयं वातावरण निर्माणाय अस्ति इदानीं संकेतरूपेण एतदेव वदामि देहल्यां युगपत् इदानीं 800 संभाषण शिबिराणि चलिष्यन्ति 1008 संभाषण शिबिराणां 23 अप्रैल मासे आरम्भः पुनः 4 दिनाङ्के मई मासे 800 स्थानेषु यानि शिबिराणि चलन्ति तस्य सामूहिकं समापनम् इतिहासं भवितुं न इच्छामः वयं तु इतिहासं निर्मातुम् इच्छामः अतः इतिहास निर्मातारः भवन्तः सम्मुखे उपविष्टाः सन्ति यदि देहल्याम् इच्छन्ति इतिहासः परिवर्तितः भविष्यति देहली जनाः न इच्छन्ति तर्हि इतिहासः यथा संस्कृतस्य इदानीं पर्यन्तम् अस्ति तथा अग्रे अपि भविष्यति संस्कृतं मृतभाषारूपेण जनाः वदेयुः अमृतत्वस्य बोधः अमृतपानस्य दायित्वम् अस्माकं सर्वेषाम् अस्ति करिष्यन्ति खलु देहल्यां प्रतिजनस्य मुखे अमृतपानं कारणीयं संस्कृतस्य अमृतं पायामः इच्छन्ति वा आम् न सर्वे उत्साहेन वयम् एतत् साधयामः मिलित्वा साधयामः सर्वेपि आचार्याः सर्वेपि छात्राः अत्र किमपि वयभेदः नास्ति अत्र किमपि पदभेदः नास्ति सर्वे मिलित्वा इदानीं देहल्याम् एकं वायुमण्डलम् आनयामः सर्वे अपि देहली जनाः स्वाभिमानेन वक्तुं शक्नुयुः मम देशो भारतं मम भाषा संस्कृतं नमो नमः।